सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। त्रयोदशं दशकं षष्ठः श्लोकः। ततः शूलं कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदंस्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः। पदच्छेदः। ततः शूलं कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दति एनत् करकलितचक्रप्रहरणात् समारुष्टः मुष्ट्या सः खलु वितुदन् त्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः। अन्वयः। ततः कालप्रतिमऋषि दैत्ये शूलं विसृजति सति एनत् करकलितचक्रप्रहरणात् त्वयि छिन्दति सति सः खलु समारुष्टः त्वां मुष्ट्या वितुदन् गलन्माये त्वयि जगन्मोहनकरीः मायाः समतनोत्। ततः अनन्तरं गदापातानन्तरं यदा सुदर्शनं धृत्वा भगवान् अशोभत तदा करकमलात् गदायाः अधःपतने अपि अव्याकुलहृदयतया वैष्णवतेजःप्रकाशः। ततः कालप्रतिमऋषिदैत्ये दैत्ये इत्यस्य विशेषणं कालप्रतिम ऋषि। कालः संहारकालः। प्रतिम सदृश उत्तरपदस्थे सदृशवाचकः प्रतिम शब्दः। कालप्रतिम रुट् दैत्यः तस्मिन् संहारकाले एव अत्यन्तं क्रोधाकुले जगत्संहारकारी कालाग्नि रुद्रसदृश कोपाकुले अन्तकवत् अतीव कुपिते दैत्ये हिरण्याक्षे दैत्ये शूलं विसृजति सति शूलं क्षिप्तवती सति शूलं प्रक्षिपति सति प्रयोक्तुम् उद्यच्छति सति। भागवते वर्णितमस्ति भगवन्तं प्रति आपततीं हिरण्याक्षस्य गदां भगवान् लीलया जग्राह इति। भगवान् पुनः तां गदाम् असुराय एव दत्तवान्, परन्तु सः गदां स्वीकर्तुं न ऐच्छत्। ततः सः शूलं गृहीतवान्। एनत् इदम् असुरेण क्षिप्तम् इदं शूलं त्रिशूलं करकलितचक्रप्रहरणात् करे कलितं यत् चक्रं तस्य प्रहरणात् भगवतः करे हस्ते धृतस्य सुदर्शनचक्रस्य प्रहारात् त्वयि छिन्दति सति श्रीवराहमूर्तौ छिन्दति शूलं द्विधा कुर्वति सति। वराहमूर्तिः सुदर्शनचक्रेण तस्य शूलं द्विधा कृतवान्। तदा किम् अभवत्? सः दैत्यः खलु समारुष्टः अत्यर्थं क्रुद्धः सन् पूर्वस्मादपि अति कुपितः त्वां भगवन्तं मुष्ट्या वितुदन्। अधुना असुरस्य मुष्टिप्रयोगः। मुष्ट्या दृढं भगवन्तं ताडयन् पीडयन् मुष्टीकृताभ्याम् उभाभ्यां कराभ्यां भगवतः उरसि दृढं प्रहरन् तथापि अभीष्टालाभे सति तथापि जयं न प्राप्तवान् इत्यस्मात् गलन्माये त्वयि गलन्ती माया यस्मात् तस्मिन् त्वयि
एवंविधाः मायाः गलन्त्यः दूरस्थाः भवन्ति यस्मात् सः तथा गलन्माये त्वयि भगवान् मायाधीशः भगवत्पुरतः अन्यस्याः मायायाः निष्फलत्वम् अकिञ्चित्करत्वं सूचितम् त्वयि तादृशे भगवति जगन्मोहनकरीः मायाः जगतां मोहनकरीः भगवत् इतर समस्तसम्मोहनकरीः त्वदितर जनसम्मोहन सम्पादयित्रीः मायाः समतनोत् किल सम्यक् प्रायुङ्क्त सम्पूर्वकात् तनुविस्तारे इत्यस्मात् लङि परस्मैपदे प्रथमपुरुष एकवचनं सः असुरः भगवति मायाप्रयोगान् कर्तुम् आरब्धवान् इत्यर्थः असुरः समारुष्टः भगवन्तं मुष्ट्या वितुदन् गलन्माये भगवति जगन्मोहनकरीः मायाः समतनोत् किल अयं वार्तायाम् भागवते तृतीये स्कन्धे 19 अध्याये असुरः ज्वलज्वलनलोलुपम् अतितीक्ष्णं त्रिशिखं शूलं त्रिशूलं धृतमूर्तये यज्ञवराहाय जग्राह तस्य शूलं भगवान् सुदर्शनचक्रेण छिच्छेद पश्चात् सः अत्यर्थं क्रुद्धः सन् भगवन्तं मुष्ट्या दृढन् ताडयन्नपि स्वाभीष्टम् अलभमानः भगवति बहुविधां मायां प्रायुङ्क्त चण्डाः वायवः प्रववुः पांसवं तमः धूलिनिमित्त अन्धकारः ऐरयन् ग्रावाणः पाषाणाः दिग्भ्यः निपेतुः इत्यादयः दैत्यस्य मायाप्रयोगाः बहुधा वर्णिताः भागवते अनन्तरं ततः संहारकाले एव क्रोधाकुले हिरण्याक्षे त्रिशूलं प्रक्षिपति शूले च भगवतः सुदर्शनचक्रेण द्विधा भग्ने सति सः असुरः अत्यर्थं क्रुद्धः सन् भगवन्तं मुष्ट्या दृढं ताडयन्नपि स्वाभीष्टम् अलभमानः गलन्माये भगवति जगन्मोहनकरीः मायाः सम्यक् प्रायुङ्क्त ततः शूलं कालप्रतिमऋषिदैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुतंस्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं धन्यवादः